सोम इंद्राने संतुष्टो व्रतोः। पुन्हा वायू पुणे, पुन्हा वायू पुणे। ओम ह्रीं श्रीं चामुण्डाय नमः। चामुण्डाय आवाहयामि, स्थापयामि, पूजयामि। चामुण्डाय स्नानं नमः, गन्धं नमः, पुष्पाणि गोष्ठ, अक्षत पञ्चामृत नैवेद्य, आचमनं सदा प्रार्थना। चामुण्डे मुण्डमथनी मुण्डमाला प्रशोभिता अष्टाट्टहासमोदिता नमस्यात्मविभूतये। ओम चामुण्डाय नमः, सन्तुष्टो वरदो भव। ଠାକୁର ଆଚାର୍ଯ୍ୟ ଅଷ୍ଟଦଳ। କାଲି ବୁଲି ହବନି ଟୋଟାଲି। ଓମ୍ ଚଣ୍ଡିକା ଧ୍ୟାୟେ, ଅଷ୍ଟଦଳ ପଦ୍ମ मध्ये चण्डिकां ध्यात्वा ॐ ह्रीं श्रीं चण्डिकाय नमः। चण्डिकाय आवाहयामि, स्थापयामि, पूजयामि। चण्डिकाय स्नानं नमः, गन्धं नमः, पुष्पाणि भूषण, अक्षत पञ्चामृत नैवेद्य, आचमनं सुरा प्रार्थना। ॐ कात्यायनी दशभुजा महिषासुरमर्दिनी प्रसन्न वरदां देवी वरदां नमाम्यहम्। चण्डिकाय नमः, सन्तुष्टो।